शिवपुराणं द्वितीयोऽध्यायं मुनिप्रश्नानामुत्तराणि। सूतोवाच साधु पृष्ठं सदा वो वस्त्रैलोक्यहितकारकं गुरुं स्मृत्वा भवत्स्नेहात् वक्ष्ये तच्छृणुतादरात् वेदान्तसारसर्वस्वं पुराणं शैवमुत्तमं सर्वाघौघोद्धारगारं परत्र परमार्थदम् कलिकल्मषविध्वंसी यस्मिन् शिवयशः परं विजृम्भते सदा विप्राश्चतुर्वर्गफलप्रदं तस्याध्ययनमात्रेण पुराणस्य द्विजोत्तमाः सर्वोत्तमस्य शैवस्य ते यास्यन्ति सुसद्गतिं तावद्विजृम्भते पापं ब्रह्महत्या पुरःसरं यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् कलिमहोत्पाधा सञ्चरिष्यन्ति निर्भयाः यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि शास्त्राणि विवदन्ते परस्परं यावच्छिवपुराणं हि नोदेष्यन्ति जगत्यहो तावत् स्वरूपं दुर्बोधं शिवस्य महतामपि यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावमद्यमठा क्रूरा सञ्चरिष्यति निर्भयाः यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वपुराणानि प्रगर्जन्ति महीतले यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि तीर्थानि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वे मुदा मन्त्रा विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वाणि क्षेत्राणि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वाणि पीठानि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वाणि दानानि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वे च ते देव विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वे च सिद्धान्तं विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले अस्य चैव पुराणस्य कीर्तनश्रवणाद्विजाः फलं वक्तुं न शक्नोमि काल्स्न्येन मुनिसत्तमाः तदापि तस्य माहात्म्यं वक्ष्ये किञ्चित् वो नखाः चित्तमाधाय शृणुत व्यासनोक्तं पुरा मम एतच्छिवपुराणं हि श्लोकं श्लोकार्धमेव जा यः पठेत् भक्तिसंयुक्तः स पापान् मुच्यते क्षणात् एतच्छिवपुराणं हि यः प्रत्यहमतन्त्रितः यथाशक्ति पठेत् भक्त्या सजीवन्मुक्त उच्यते एतच्छिवपुराणं हि यो भक्त्यार्चयते सदा दिने दिनेश्वमेधस्य फलं प्राप्नोत्यसंशयम् एतच्छिवपुराणं यः साधारणपदेच्छया अन्यदशृणुयातस्तो अभिमत्तो मुच्येत पातकात् एतच्छिवपुराणं यो नमस्कुर्यात् तदूरतः सर्वदेवार्चनफलं सप्राप्नोति न संशयः एतच्छिवपुराणं वै लिखित्वा पुस्तकं स्वयं यो दद्याच्छिवभक्तेभ्यः तस्य पुण्यफलं शृणु अदितेषु च शास्त्रेषु वेदेषु व्याकृतेषु च यत्फलं दुर्लभं लोके तत्फलं तस्य सम्भवेत् एतच्छिवपुराणं हि चतुर्दश्यामुपोषितः शिवभक्तसभायां यो व्याकरोति स उत्तमः प्रत्यक्षरं तु गायत्री पुरश्चर्याफलं लभेत् इह भुक्त्वा किलान् कामान् अन्ते निर्वाणतां व्रजेत् बोषितश्चतुर्दश्यां रात्रौ जागरणान्वितः यः पठेत् शृणुयाद्वापि तस्य पुण्यं वदाम्यहं कुरुक्षेत्रादिनिखिल पुण्यतीर्थेष्व अनेकशः आत्मतुल्यधनं सूर्यग्रहणे सर्वतोमुखे विप्रेभ्यो व्यासमुखेभ्यो दत्वा यत्फलमश्नुते तत्फलं सम्भवेत् तस्य
सत्यं सत्यं न संशयः एतच्छिवपुराणं हि गायते योऽप्यहर्निशम् आज्ञां तस्य प्रतीक्षेरन् देवा इन्द्रपुरोगमाः एतच्छिवपुराणं यः पठन् शृण्वन् हि नित्यशः यद्यत्करोति सत्कर्म तत्कोटिगुणितं भवेत् समाहितः पठेद्यस्तु तत्र श्रीरुद्रसंहितां स ब्रह्मग्नोऽपि भूतात्मा त्रिभिरेव दिनैर्भवेत् तां रुद्रसंहितां यस्तु भैरवप्रतिमान्तिके त्रिः पठेत् प्रत्यहं मौनि स कामानखिलान् लभेत् तां रुद्रसंहितां यस्तु सम्पठेत् पठबल्बिल्वयोः प्रदक्षिणां प्रकुर्वाणो ब्रह्महत्या निवर्तते कैलाससंहिता तत्र ततोऽपि परमा स्मृता ब्रह्मस्वरूपिणी साक्षात् प्रणवार्थप्रकाशिका कैलाससंहितायास्तु माहात्म्यं वेत्ति शङ्करः कृष्णं तदर्थं व्यासश्च तदर्थं वेत्म्यहं द्विजाः तत्र किञ्चित् प्रवक्ष्यामि कृष्णं वक्तुं न शक्यते यज्ञात्वा तत्क्षणाल्लोकश्चित्तशुद्धिमवाप्नुयात् न नाशयति यत्पापं सारौद्री संहिता द्विजाः तन्न पश्याम्यहं लोके मार्गमाणोऽपि सर्वदा शिवेनोपनिषत्सिन्धु मन्थनोत्पादितां मुदा कुमारयार्पितां तां वै सुधां पित्वामरो भवेत् ब्रह्महत्यादिपापानां निष्कृतिं कर्तुमुद्यतः मासमात्रं संहितां तां पठित्वा मुच्यते ततः दुष्प्रतिग्रहदुर्भोज्य दुरालापादिसम्भवं पापं सकृत्कीर्तनेन संहिता सा विनाशयेत् शिवालये बिल्ववने संहितां तां पठेत्तु यः सत्फलमवाप्नोति तद्वाचोऽपि न गोचरे संहितां तां पठन् भक्त्या यश्राद्धे भोजयेद्विजान् तस्य ये पितरः सर्वे यान्ति शम्भोः परं पदं चतुर्दश्यां निराहारो यः पठेत् संहितां च तां बिल्वमूले शिवः साक्षात् सदेवैश्च प्रपूज्यते अप्यन्या संहितास्तत्र सर्वकामफलप्रदाः उभे विशिष्टे विज्ञेये लीलाविज्ञानपूरिते तदिदं शैवमाख्यातं पुराणं वेदसंविदं निर्मिदं तच्छिवेनैव प्रथमं ब्रह्मसंविदं विद्येशं च तथा रौद्रं वैनायकमधौमिकं मात्रं रुद्रेकादशकं कैलासशतरुद्रकं कोटिरुद्रसहस्राद्यं कोटिरुद्रं तदैव च वायवीयं धर्मसंज्ञं पुराणमिति वेदतः संहिता द्वादशमिदा महापुण्यतरामदाः तासां संख्यां ब्रुवे विप्रा शृणुतादरदोऽखिलं विदेद्येशं दशसाहस्रं रुद्रं वैनायकं तदा हौमं मातृपुराणाख्यं प्रत्येकाष्टसहस्रकं त्रयोदशसहस्रं हि रुद्रेकादशकं द्विजाः षट्सहस्रं च कैलासं चतुरुद्रं तदर्थकं कोटिरुद्रं त्रिगुणनिदम् एकादशसहस्रकं सहस्रकोटिरुद्राख्यमुदितं ग्रन्थसंख्यया वायवीयं काब्धिशतं धर्मं रविसहस्रकं तदेवं लक्षसंख्याकं शैवसंख्याविभेदतः व्यासेन तत्तु संक्षिप्तं चतुर्विंशत्सहस्रकं शैवं तत्र चतुर्थं वै पुराणं सप्तसंहितं शिवे सङ्कल्पितं पूर्वं पुराणं ग्रन्थसंख्यया शतकोटिप्रमाणं हि पुरा सृष्टौ सुविस्तृतं व्यस्तेष्टादशदा चैव पुराणे द्वापरादिषु चतुर्लक्षेण संक्षिप्ते कृते द्वैपायनादिभिः प्रोक्तं शिवपुराणं हि चतुर्विंशत्सहस्रकं श्लोकानां संज्ञया सप्तसंहितं ब्रह्मसंहितं विदेश्वराख्या तत्राद्या रौद्री ज्ञेया द्वितीयका तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका पंचमी चैव मौम्याख्या षष्ठी कैलाससंज्ञा सप्तमी वायवीयाख्या सप्तैवं संहितां वदा ससप्तसंहितं दिव्यं पुराणं शिवसंज्ञकं वरिवर्ती ब्रह्मतुल्यं सर्वोपरिगतिप्रदम् एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु सजीवन्मुक्त उच्यते श्रुतिस्मृतिपुराणेतिहासा आगमशदानि च
एतच्छिवपुराणस्य नार्हत्यल्पां कलामपि शैवं पुराणममलं शिवकीर्तितं तत् व्यासेन चैव प्रवणेन च सङ्गृहीतं संक्षेपतः सकलजीवगुणोपकारं तापत्रयज्ञमदुलं शिवदं सदां हि विगैतवो धर्मयुगः प्रगीतो वेदान्तविज्ञानमयः प्रधानः अमल्सरान्तर्बुधवेद्यवस्तु സംക്ലിപ്തമന്ത്രൗഘ ത്രിവർഗയുക്തം. இன்னொரு பாடபேதம் இருக்கு. அமல்சராந்தர்புதவேத்யவஸ்து சசங்கமம் த்ரௌக த்ரிவர்கியுக்தம். சைவம் புராண திலகம் கலு சத் புராணம் வேதாந்த வேத விலசத் பரவஸ்து கீதம் யோ வை படேச்ச சுணுயாத் பரமாதரேண शंभु प्रियस्सखिलभेत् परमां गतिं वै. श्री शिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायां द्वितीयोऽध्यायः.